हरि ओम्। अद्य अहम् एकं नूतनकथां वदामि संस्कृतभाषायाम्। आङ्ग्लभाषायां प्रसिद्धकथा फाक्स् एण्ड् ग्रेप्स्। मूढः जम्बूकः। एकं वनं, वने एकः जम्बूकः भवति। तस्य बुभुक्षा भवति। सः आहारार्थं भ्रमति। अत्र पश्यति किमपि न प्राप्नोति, तत्र पश्यति तत्रापि किमपि न प्राप्नोति। सः श्रान्तः भवति, खिन्नः च अपि। सः वामतः पश्यति, दक्षिणतः पश्यति, पुरतः पश्यति, पृष्ठतः पश्यति। सः द्राक्षाफलानि पश्यति। द्राक्षाफलानि द्राक्षालतायां सन्ति, उपरि सन्ति। तस्य महान् सन्तोषः, तस्य मुखे रसः भवति। सः द्राक्षाफलानि प्राप्तुं प्रयत्नं करोति। सः उत्पतति, एकवारम् उत्पतति, द्विवारम् उत्पतति, त्रिवारम् उत्पतति, पुनः उत्पतति। किन्तु द्राक्षाफलानि उपरि सन्ति, गृहीतुं न शक्नोति। सः फलानि गृहीतुं न शक्नोति। जम्बूकः कुपितः भवति, बहु कुपितः भवति। सः द्राक्षाफलानि दूषयति। द्राक्षाफलानि आम्लानि इति वदति। अनन्तरम् अन्यत्र भोजनम् अन्वेष्टुं गच्छति। धन्यवादः।